गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः दशकं महाबली महाबलिदर्पशमनं प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजिद्र रजयन्नञ्जलिं सम् मत्त किं ते समभिलषितं विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये मक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेगं शमयितुमनादैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिधत्वं सर्वं देहीति दे तु निगदिते दे कस्य हास्यं न वा विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां स यस्मादर्पात्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं च गाढो गाढोपशान्दी पादत्रय्या यदि न मुदितो विष्टपैर्णापि तुक्ष्येदित्युक्तेऽस्मिन् वरद भवते धादुकामेधतोऽयं दैत्याचार्यस्तव घलु परीक्षार्थिनप्रेरणार्थं मा मा देयं हरिरयमिति व्यक्तमेवाबभाषे याजत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया तुभ्यं चित्रं चित्रं सकलमपि स पूर्वं निस्सन्देहं दिदिकुलपदौ त्वय्य शेषार्पणं तद्व्यादन्वाने मुमुचुदृषयः सामरा पुष्पवर्षं दिव्यं रूपं तव च ददितं पश्यतां विश्वभाजामुच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्ढभाण्डं त्वत्पादाग्रं निजपदगदं। पुण्डरीवोद्भवोऽसौकुण्डीतोयैरसि चदपुनाद्यज्जलं विश्वदोकान् हर्षोत्कर्षात् सुबहुनृदे घेचरैरुत्सवेऽस्मिन् ढेरीं निघ्नन् भुवनमजरज्जाम्बवान् भक्तिशाली दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेदैर्भवदनुचरैः सङ्गदाभङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राक्षिदास्म किं वो युद्धैरिति बलिगिरातेधपातालमापू पाशैर्बद्धं पदगपदिना पदग दैत्यमुच्चैरवादीस्तार्तिकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्बं वदन्तं प्रह्लादस्तं स्वयमुपगतो दर्पोचित्यै विहिदमखिलं दैत्यसिन्धोऽसि पुण्यैर्लोगस्तेस्तु त्रिदिवविचयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैसन्दानितमघवर पाहि वादालयेश